श्रीवायुस्तुतिः। वासुदेवं सदानन्दतीर्थं नन्दसन्दोहसन्दानशीलं स्वामिनं सच्चिदानन्दरूपं नन्दयामो वयं नन्दतीर्थं। श्रीहनुमन्तमेकान्तभाजं राघव श्रीपदाम्भोजभृङ्गं मारुतिं प्राणिनां प्राणभूतं नन्दयामो वयं नन्दतीर्थं। भीमरूपं परं पीतवासं भारतं भारतश्रीललामं भूभरध्वंसिनं भारतीशं नन्दयामो वयं नन्दतीर्थं। देवचूडामणिं पूर्णबोधं कृष्णपादारविन्दैकदासं चित्तचिन्तामणिं पूर्णभाजां नन्दयामो वयं नन्दतीर्थं। मायिगो मायुमायान्धकार ध्वंसमार्ताण्डमूर्तीयमानं सज्जनानन्दसन्दोहधेनुं नन्दयामो वयं नन्दतीर्थं। इन्दिराकान्तमानन्दमूर्तिं सुन्दरीमिन्दिरामिन्दुकान्तिं दासमेघं तथा तत्त्वदीपं नन्दयामो वयं नन्दतीर्थम्। इति श्रीलघुवायुस्तुतिः समाप्ता।